दशमस्कन्धः अथ षट्चत्वारिंशोऽध्यायः 46th chapter रागं भागेश्री। श्रीशुक उवाच वृष्णीनां प्रवरो मन्त्री कृष्णस्य दयितः सखा शिष्यो बृहस्पते साक्षात् उद्धवो बुद्धिसत्तमः तमा भगवान् प्रेष्टं भक्तमेकान्तिनं क्वचित् गृहीत्वा पाणिना पाणिं प्रपन्नार्तिहरो हरिः गच्छ उद्धवव्रजं सौम्य पित्रोर्नो प्रीतिमावह गोपीनामद्योगादिं मत्सन्देशैर्विमोचय तामन्मनस्का प्राणामदर्ते त्यक्तदैहिकाः मामेव दयितं प्रेष्टम् आत्मानं मनसा गताः ये त्यक्तलोकधर्माश्च मदर्थे तां विवर्भ्यहम् महिता प्रेयसां प्रेष्टे दूरस्थे गोकुलस्त्रियः स्मरन्त्यो गविमुह्यन्ते विरहोत्कण्ठ्य विह्वलाः धारयन्त्यतिकृच्छ्रेण प्रायः प्राणान् कथञ्चन प्रत्यागमन सन्देशैः वल्लभ्यो मे मदात्मिकाः। श्रीशुक उवाच इत्युक्तौ उद्धवो राजन् सन्देशं वक्तुरादितः आदाय तवारुह्य प्रयो नन्दगोकुलं प्राप्त्वा श्रीमानिं लोचति विभावसौ चन्नयानः प्रविशता पशूनां कुररेणुभिः वासितार्तेऽभियुध्यद्भिः नादितं शुष्पिभिर्वृषैः धावन्तीभिश्च वात्राभिः ऊर्ध्वो भारे स्ववत्सकान् इतस्ततो विलङ्घद्भिः गोवत्सैः मण्डितं सितैः गोदोह शब्दाभिरवं वेणूनां विस्मरेण च गायन्तीभिश्च कर्माणि शुभानि बलकृष्णयोः स्वलङ्कृताभिः गोपीभिः गोपैश्च सुविराजितम् अग्र्यर्कादिति गोविप्रविदेवार्चनान्वितैः धूपदीपैश्च माल्यैश्च गोपावासैर्मनोरमम् सर्वतः पुष्पितवनं द्विजालिकुलनादितम् हंसकारण्डवाकीर्णैः पद्मषण्डैश्च मण्डितम् तमागतम् समागम्य कृष्णस्य अनुजनं प्रियम् नन्दप्रीतः परित्यज्य वासुदेवधियार्चयत् भोजितं परमान्नेन संविष्टं कृशिभौ सुखं गतश्रमं पर्यपृच्छत् पादसंवाहनादिभिः कच्चिदङ्गमहाभागं सखा निःशूरनन्दनः आस्ते कुशल्यपत्याद्यै युक्तो मुक्तसुहृत्कृतः दिष्ट्यागं सोहतः पापः सानुगस्वेन पाप्पना साधूनां धर्मशीलानां यदूनां द्वेष्ट्यः सदा अपि स्मरति न कृष्णो सुहृदः सखेन गोपान् व्रजं च आत्मना तं गावो वृन्दावनं गिरिम् अप्यायास्यति गोविन्दः स्वजनान् सकृदीक्षितुं तर्हि द्रक्ष्याम तद्वक्त्रं सुनसं सुस्मिते क्षणं दावाग्ने वृषसर्पा च रक्षिताः दुरत्येभ्यो मृत्युभ्यः कृष्णेन सुमहात्मना स्मरतां कृष्णवीर्याणि लीलापाङ्गनिरीक्षितम् हसितं भाषितं च अङ्गसर्वानशीलाक्रियाः सरिच्छैलवनोहारेशानुकुन्द पदभूषितान् आक्रीडानि क्षमानानां मनो याति तदात्मता मन्ये कृष्णं च रामं च प्राप्तो इह सुरोत्तमो सुराणामहदर्थाय गर्गस्य वचनं यथा कंसं नागा प्राणं मल्लौ गजपतिं तथा अवदिष्टां लीलयैव पशूनिव मृगादिवः तालत्रयं महासारं धनुर्यष्टिमिवेपराट पवञ्जैकेन हस्तेन सप्ताहमददागिरिं प्रलम्बोदेनुको अरिष्टः तृणावर्तो बकादयः दैत्यासुरासुरजितो हतायेन इह लीलया। श्रीशुक उवाच इति संस्मृत्य नन्दकृष्णानुरक्तधीः अत्युत्कण्ठो भवत्तूष्णे प्रेम प्रसरविह्वलः यशोदावन्यमानानि पुत्रस्य चरितानि च शृण्वन्ति अश्रूण्यवास्राक्षीत् स्नेहकृतपयोदरा तयोरित्थं भगवती कृष्णे नन्दयशोदयोः वीक्ष्यानुरागं परमं नन्दमाह उद्धवो मुदा उद्धव उवाच
युवा श्लाघ्यतनो देहिनामिगमानद नारायणे अखिल गुरो यत्कृता मतिरीदृशे एतो हि विश्वस्य च बीजयोनि रामो कुन्दः पुरुषः प्रधानम् अन्वीयभूतेषु विलक्षणस्य ज्ञानस्य चेषा तैमौ पुराणो यस्मिन् जन प्राणवियोगकाले क्षणं समावेश्य मनो विशुद्धम् निर्हृत्य कर्माशयमाशु याति परां गतिं ब्रह्ममयोर्कवर्णः तस्मिन् भवन्तौ अखिलात्महेतौ नारायणे कारणमत्यमूर्तौ भावं विदत्तामितरा महात्मन् किं भावशिष्टं युवयो सुकृत्यम् आगमिष्यति दीर्घेन कालेन व्रजमच्युतः प्रियं विदास्यते विप्रोः भगवान् सात्वतामतिः हत्वा कंसं रङ्गमध्ये प्रतीपं सर्वसात्वतां यदा हवः समागत्य कृष्णस्तत्यं करोति तत् मा किद्यदं महाभागो दृक्ष्यत कृष्णमन्तिके अन्तर्हृदि सबूतानामास्ते ज्योतिर्वैदसे न हि अस्याति प्रियः कश्चित् न प्रियो वत्स्यमानिर्मानिनः न उत्तमो न अधमो नापि समानस्य समोऽपि वा न माता न पिता तस्य न भार्या न सुतादयः न आत्मीयो न परश्चापि न देहो जन्म एव च न चास्य कर्म वा लोके सदसन्निश्चयो निशो क्रीडार्थस्योऽपि साधूनां परित्राणाय कल्पते सत्त्वं रजस्तमेति भजते गुणान् क्रीडन्नतीतोऽत्र गुणैः सृजत्यवति हन्त्यजः यथा भ्रमरिका दृष्ट्या भ्राम्यतीव महीयते चित्ते कर्तरि तत्रात्मा कर्तेवाहं धिया स्मृतः युवयोरेव नैवात्मजो भगवान् नरिः सर्वेषाम् आत्मजो यात्वा पिता माता स ईश्वरः दृष्टं श्रुतं भूत भवद्भविष्यत् तास्तुः चरिष्टुः महदल्पकं च विनाच्युता वस्तुतरां न वाच्यं स एव सर्वं परमार्थभूतः एवं निशाचोऽव्यतीता नन्दस्य कृष्णानुचरस्य राजन् गोप्य समुत्थाय निरूप्य दीपान् वास्तून् समभ्यर्च्य ददीन्यमन्तन् ता दीपदीप्तैर्मणिभिः विरेजु रज्जुर्विकर्षद्भुजकङ्कणसृजः चलन्नितम्बस्तनहारकुण्डलक्षक्कपोलारुणकुङ्कुमाननाः उद्गानामरविन्दलोचनम् व्रजाङ्गनानां दिवम् अस्पृशद्दिग्ध्वनिः दग्धश्च निर्मन्थन शब्दमिश्रितो निरस्यते येन विशापमङ्गलम् भगवत्युदिते सूर्ये नन्दद्वारे व्रजोकसः हरिष्ट्वारतं शातकौम्भम् कस्यायम् इति चाब्रुवन् अक्रूर आगत किं वा कंसस्यार्थसाधकः येन नीतो मधुपुरी कृष्णः कमललोचनः किं साधयिष्यति अस्माभिः वर्तुः प्रेतस्य निष्कृतिम् इति स्त्रीणा वदन्तीना बुद्धभोगात्कृतां हि कः इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे नन्दशोकापनयनं नाम षट्चत्वारिंशोऽध्यायः। श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः। गोपिका जीवनस्मरणं गोविन्दा गोविन्दा।